ॐ श्रौत्रार्हन्ति चणैर्गुण्यैर्महर्षिभिरहर्यन्तोष्टूयमानोऽप्यगुणो विभुर्विजयतेतरां पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। नमः सर्वेभ्यः श्रोतृभ्यः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र तिङन्ते णिच् प्रकरणं पठन्तः स्मः। प्रकरणस्य अस्य अस्माकं क्रमे तत्र 14 पाठः गतपाठः प्रवृत्तः। अस्मिन् पाठे तत्र सर्वादौ तावत् वयं क्रीं जीनां णौ इति सूत्रे यानि उदाहरणानि सन्ति तानि उदाहरणानि दृष्टवन्तः। क्रापयति इति विगतपाठे रूपाणि वक्तुम् आरब्धानि आसन्, तानि उक्तानि। ततः जापयति, अध्यापयति इत्यादीनि अपि उदाहरणानि साधितानि। ततः इङ् धातोः लुङि कश्चन विशेषः दृष्टः। तत्र णौ च संश्चङोः इत्युक्तम्। सन्परे चङ्परे चणौ इङो गाङ् वा स्यात्। अध्यजीगपत् इति गाङादेशपक्षे अध्यापिपत् इति गाङादेशाभावपक्षे रूपं साधितम्। ततः सिद्ध्यतेरपारलौकिके इति सूत्रं पठितं। सूत्रस्य अर्थः दृष्टः यत् ऐः लौकिके अर्थे विद्यमानस्य सिद्ध्यतेः एव आत्वं स्यात् णौ इति। तत्र अन्नं साधयति इति उदाहरणं साधितं। साधयति इति साधितं। तत्र आत्वम् अभूत् यतोहि अयं विषयः ऐः लौकिकः विषयः इति कृत्वा। तदेव तत्र उक्तं निष्पादयति इत्यर्थः। पारलौकिकः यदि विषयः भवति तर्हि तत्र तु सेधयति, नाम तत्र आत्वं न भवति। अतः तत्र उक्तम् अपारलौकिके किं तापसः सिद्ध्यति तत्त्वं निश्चिनोति तं प्रेरयति सेधयति तापसं तपः इति। एवं खलु। ततः वीधातोः विशेषः पठितः। प्रजने वीयतेः अस्य ऐचः आत्वं वा स्याण्णौ इति। प्रजने अर्थे इत्युक्तं वापयति वाययति वागाः पुरोवातः इति। प्रजनार्थः अत्र अस्ति, अतः गर्भं ग्राहयति इत्यर्थः अत्र भवति इति तत्र उक्तम्। ततः ऊदुपधाया गोहः इति गुहधातोः ऊदादेशः उपधायाः यः पूर्वं पठितः सः स्मारितः। तत्र गूहि इति भवति धातुः ण्यन्तः। अस्य ण्यन्तस्य धातोः रूपाणि अग्रे वयं वदिष्यामः, वक्तव्यानि सन्ति। गतपाठस्य अन्ते व्याख्यापङ्क्तयः इत्थमासन्। वीयतेः इति नश्यनानिर्देशः वीगतिप्रजनस्थानार्जनोपार्जनेषु इत्यस्य लुग्विकरणस्थत्वात्, किन्तु यकानिर्देशोऽयं तेन ज्ञेयोऽपि ग्रहणं तस्यापि सम्प्रसारणे वीधातूना तुल्यत्वादिति केचित्। वस्तुतस्तु ज्ञेयो न ग्रहणं तस्य प्रजनार्थकत्वाभावात् तस्य णौ शाच्छासा इति पुगपवादयुग्विधानेन व्यायतीति रूपे विशेषाभावात् चेति शब्देन्दुशेखरे प्रपञ्चितम्। गर्भं ग्राहयति इति पुरोवातकाले गावो गर्भं गृह्णन्ति इति प्रसिद्धिः। अथ गुः संवरणे इत्यस्य गुणनिमित्ते अजादौ प्रत्यये परे
उपधायाः ऊत्वविधिं स्मारयति। ऊदुपधाया गोहः इति एतावत्पर्यन्तः च व्याख्यागतः भागः अस्माभिः गते पाठे पठितः। एतावांश्च विशेषः गते पाठे प्रवृत्तः। अयं 14 पाठः अस्मत्क्रमे प्रवृत्तः अभूत् णिच् प्रकरणस्य। अधुना तावत् णिच् प्रकरणस्यास्य अस्मत्क्रमे 15 पाठः तत्र भवति आरब्धः। तत्र अग्रे कथयति गूहयतीति व्याख्याता कथयति लघुपदगुणापवादः उत्वम् इति भावः। समीचीनम्। अतः लघुपदगुणः अत्र न भवति। तर्हि लिटि परस्मैपदपक्षे गूहयति, गूहयतः, गूहयन्ति, गूहयसि, गूहयथः, गूहयथा, गूहयामि, गूहयावः, गूहयामः एवं किल। गुः संवरणे धातुः अत्र भौवादिकः इति गतपाठे अपि अस्माभिः स्मृतमासीत्। आत्मनेपदपक्षे गूहयते, गूहयेते, गूहयन्ते, गूहयसे, गूहयेथे, गूहयध्वे, गूहये, गूहयावहे, गूहयामहे। ततः लिटि परस्मैपदपक्षे गूहयाञ्चकार, गूहयाञ्चक्रतुः, गूहयाञ्चक्रुः, गूहयाञ्चकर्थ, गूहयाञ्चक्रतुः, गूहयाञ्चक्र, गूहयाञ्चकार, गूहयाञ्चक्र, गूहयाञ्चकृव, गूहयाञ्चकृम। ततः भुविलिटि गूहयां बभूव, गूहयां बभूवतुः, गूहयां बभूवुः, गूहयां बभूविथ, गूहयां बभूवथुः, गूहयां बभूव, गूहयां बभूव, गूहयां बभूविव, गूहयां बभूविम। असिलिटि गूहयामास, गूहयामासतुः, गूहयामासुः, गूहयामासिथ, गूहयामासथुः, गूहयामास, गूहयामास, गूहयामासिव, गूहयामासिम। आत्मनेपदपक्षे गूहयाञ्चक्रे, गूहयाञ्चक्राते, गूहयाञ्चक्रिरे, गूहयाञ्चकृषे, गूहयाञ्चक्राथे, गूहयाञ्चकृड्भे, गूहयाञ्चक्रे, गूहयाञ्चकृवहे, गूहयाञ्चकृमहे। लुटि परस्मैपदपक्षे गूहयिता, गूहयितारौ, गूहयितारः, गूहयितासि, गूहयितास्थः, गूहयितास्थ, गूहयितास्मि, गूहयितास्वः, गूहयितास्मः। आत्मनेपदपक्षे गूहयिता, गूहयितारौ, गूहयितारः, गूहयितासे, गूहयितासाथे, गूहयिताध्वे, गूहयिताहे, गूहयितास्वहे, गूहयितास्महे। लृटि परस्मैपदपक्षे गूहयिष्यति, गूहयिष्यतः, गूहयिष्यन्ति, गूहयिष्यसि, गूहयिष्यत्थः, गूहयिष्यथ, गूहयिष्यामि, गूहयिष्यावः, गूहयिष्यामः। आत्मनेपदपक्षे गूहयिष्यते, गूहयिष्येते, गूहयिष्यन्ते, गूहयिष्यसे, गूहयिष्येथे, गूहयिष्यध्वे, गूहयिष्ये, गूहयिष्यावहे, गूहयिष्यामहे। ततः लोटि परस्मैपदपक्षे गूहयतु, गूहयतात्, गूहयतां, गूहयन्तु, गूहय, गूहयतात्, गूहयतं, गूहयत, गूहयानि, गूहयाव, गूहयाम। आत्मनेपदपक्षे गूहयतां, गूहयेतां, गूहयन्तां, गूहयस्व, गूहयेथां, गूहयध्वं, गूहयै, गूहयावहै, गूहयामहै। लङि परस्मैपदपक्षे अगूहयत्, अगूहयताम्, अगूहयन्, अगूहयः, अगूहयतम्, अगूहयता, अगूहयम्, अगूहयाव, अगूहयाम। आत्मनेपदपक्षे अगूहयता, अगूहयेताम्, अगूहयन्ता, अगूहयथाः, अगूहयेथाम्, अगूहयध्वम्, अगूहये, अगूहयावहि, अगूहयामहि। ततः विधिनी परस्मैपदपक्षे गूहयेत्, गूहयेतां, गूहयेयुः, गूहयेः, गूहयेतं, गूहयेत, गूहयेयं, गूहयेव, गूहयेम। आत्मनेपदपक्षे गूहयेत, गूहयेयातां, गूहयेरन्, गूहयेथाः, गूहयेयाथां, गूहयेध्वं, गूहयेय, गूहयेवहि, गूहयेमहि। आशीर्लिङ्गे परस्मैपदपक्षे गुह्यात्, गुह्यास्तां, गुह्यासुः, गुह्याः, गुह्यास्तं, गुह्यास्त, गुह्यासं, गुह्यास्व, गुह्यास्म। आत्मनेपदपक्षे गूहयीषीष्ठ, गूहयीषीयास्तां, गूहयीषीरन्, गूहयीषीष्ठाः, गूहयीषीयास्थां, गूहयीषीरन्, गूहयीषीष्ठाः, गूहयीषीयास्थां, गूहयीषीध्वं, गूहयीषीय, गूहयीषीवहि, गूहयीषीमहि। लङि परस्मैपदपक्षे अजूगुहत्, अजूगुहताम्, अजूगुहन्, अजूगुहः, अजूगुहतम्, अजूगुहत,
अजूगुहम् अजूगुहाव अजूगुहाम आत्मनेपदपक्षे अजूगुहत अजूगुहेताम् अजूगुहन्त अजूगुहथाः अजूगुहेथाम् अजूगुहध्वम् अजूगुहे अजूगुहावहि अजूगुहामहि लृङि परस्मैपदपक्षे अगूहयिष्यत् अगूहयिष्यताम् अगूहयिष्यन् अगूहयिष्यः अगूहयिष्यतम् अगूहयिष्यत अगूहयिष्यम् अगूहयिष्याव अगूहयिष्यामः इति इमानि अत्र भवन्ति रूपाणि। ततः अग्रे सूत्रं भवति। अग्रे वस्तुतः दुषवैकृत्ये इति कश्चन धातुः अस्माभिः पूर्वं यः पठितः तद्धातोः विषये कश्चन विशेषः उच्यमानः वर्तते। अयं धातुः तत्र दिवादौ अस्माभिः पठितः आसीत्। दुष्यति दुष्यतः दुष्यन्ति इत्यादीनि रूपाणि तत्र दृष्टानि। कश्चन विशेषः उच्यते तत्र ऊदादेशविधायकमेव अग्रे सूत्रमुच्यमानं वर्तते। तत्र सूत्रमस्ति दोषोणम् इति। कथयति तत्र दोषः इति षष्ठ्यन्तं पदं भवति, णौ इति सप्तम्यन्तं पदं भवति। व्याख्याता कथयति दोषोणौ ऊदुपधायाः इत्यनुवर्तते। नाम ऊदुपधाया गोः इत्यतः ऊत् उपधायाः इति च अनुवर्तते। दुषवैकृत्ये इति षण्विकरणः तदेव दिवादिगणे पठितः इति। तस्य कृतलघुपदगुणस्य निर्देशः एवमस्ति। ततश्च गुणविषयकम् एव इदं गुणविषयसन्दर्भे एव इदं प्रवर्तते इति भावः। मूले उक्तं किं दुष इति सुवचं नाम दुषः णौ इत्येव कथयति स्म चेदपि क्लेशो नास्ति। नाम पुगन्तलघुपदगुणत्वेन निर्देशः तत्र किमपि प्रयोजनं नास्ति। परन्तु स्वतन्त्रः मुनिः अत्र वर्तते तस्य सूत्ररचनवेलायाम्। अस्तु, अग्रे कथयति दुष्येरुपधाया ऊत् स्यात् इति व्याख्याता कथयति। मूले उक्तं खलु दुष्यतेः उपधायाः ऊत् स्यात्। अग्रे च कथयति णाविति शेषः नाम णौ इति कथयति। अग्रे दूषयति इति व्याख्याता कथयति लघुपदः गुणापवादः ऊत् इति। अपि च णौ इत्यपि यत्र आयाति खलु तत्र यथा ऊदुपधाया गोः इत्यत्र णौ इत्येतस्य प्रसङ्गः तद्वत् प्रकृते अपि एवं किल। नैव णौ क्षन्तव्य णौ इति तु सूत्रे एव अस्ति। दोषोणौ इति तावदेव। तत्र ऊदुपधाया इत्यत्र तथा नास्ति। दोषोणौ तत्र णेः प्रसङ्गः नास्ति। णेः प्रसङ्गः तु अत्रैव अस्ति। कथयति दुषोणौ इति सुवचम्। तद् मूलेपि उक्तमस्ति, व्याख्यापि कथयन् अस्ति। नाम लाघवमपि भवति। दोषोणौ इति किमर्थं वक्तव्यं, लघुपदगुणाख्यं कार्यं गौरवाय भवेत् इति। ततः अत्र रूपमेकं मूले प्रदत्तं वर्तते दूषयति। अस्य अर्थः दृष्टः आसीत् वैकृत्यार्थे भवति। अस्तु, अस्य तत्र रूपाणि वदामः। तत्र लटि परस्मैपदपक्षे दूषयति दूषयतः दूषयन्ति दूषयसि दूषयथः दूषयथ दूषयामि दूषयावः दूषयामः। आत्मनेपदपक्षे दूषयते दूषयेते दूषयन्ते दूषयसे दूषयेथे दूषयध्वे दूषये दूषयावहे दूषयामहे। लिटि परस्मैपदपक्षे दूषयाञ्चकार दूषयाञ्चक्रतुः दूषयाञ्चक्रुः दूषयाञ्चकर्थ दूषयाञ्चक्रतुः दूषयाञ्चक्र दूषयाञ्चकार दूषयाञ्चकर दूषयाञ्चकृव दूषयाञ्चकृम। भुवलिटि दूषयां बभूव दूषयां बभूवतुः दूषयां बभूवुः दूषयां बभूविथ दूषयां बभूवथुः दूषयां बभूव दूषयां बभूव दूषयां बभूविव दूषयां बभूविम। असिरिटि
दूषयामास दूषयामास तुः दूषयामासुः दूषयामासिथ दूषयामास थुः दूषयामास दूषयामास दूषयामासिव दूषयामासिमः। ततः तत्र आत्मनेपदपक्षे दूषयाञ्चक्रे दूषयाञ्चक्राते दूषयाञ्चक्रिरे दूषयाञ्चकृषे दूषयाञ्चक्राथे दूषयाञ्चकृड्वे दूषयाञ्चक्रे दूषयाञ्चक्रिवहे दूषयाञ्चक्रिमहे। ततः लुटि परस्मैपदपक्षे दूषयिता दूषयितारौ दूषयितारः दूषयितासि दूषयितास्थः दूषयितास्थ दूषयितास्मि दूषयितास्वः दूषयितास्मः। आत्मनेपदपक्षे दूषयिता दूषयितारौ दूषयितारः दूषयितासि दूषयितासे दूषयितासाथे दूषयिताध्वे दूषयिताहे दूषयितास्वहे दूषयितास्महे। तथा लृटि परस्मैपदपक्षे दूषयिष्यति दूषयिष्यतः दूषयिष्यन्ति दूषयिष्यसि दूषयिष्यथः दूषयिष्यथ दूषयिष्यामि दूषयिष्यावः दूषयिष्यामः। आत्मनेपदपक्षे दूषयिष्यते दूषयिष्येते दूषयिष्यन्ते दूषयिष्यसे दूषयिष्येथे दूषयिष्यध्वे दूषयिष्ये दूषयिष्यावहे दूषयिष्यामहे। लोटि परस्मैपदपक्षे दूषयतु दूषयतात दूषयतां दूषयन्तु दूषय दूषयतात दूषयतं दूषयत दूषयाणि दूषयाव दूषयामः। आत्मनेपदपक्षे दूषयतां दूषयेतां दूषयन्तां दूषयस्व दूषयेतां दूषयध्वं दूषयै दूषयावहै दूषयामहै। लङि परस्मैपदपक्षे अदूषयत् अदूषयताम् अदूषयन् अदूषयः अदूषयतम् अदूषयत अदूषयम् अदूषयाव अदूषयाम। आत्मनेपदपक्षे अदूषयता अदूषयेताम् अदूषयन्त अदूषयथाः अदूषयेथाम् अदूषयध्वम् अदूषये अदूषयावहि अदूषयामहि। विधिलिङ्गि परस्मैपदपक्षे दूषयेत् दूषयेतां दूषयेयुः दूषयेः दूषयेतं दूषयेत दूषयेयं दूषयेव दूषयेम। आत्मनेपदपक्षे दूषयेत दूषयेयातां दूषयेरन् दूषयेथाः दूषयेयाथां दूषयेध्वं दूषयेय दूषयेवहि दूषयेमहि। ततः आशीर्लिङ्गे परस्मैपदपक्षे दुष्यात् दुष्यास्तां दुष्यासुः दुष्याः दुष्यास्तं दुष्यास्तदुष्यासं दुष्यास्व दुष्यास्म। आत्मनेपदपक्षे दूषयीषीष्ट दूषयीषीयास्तां दूषयीषीरन् दूषयीषीष्ठाः दूषयीषीयास्थां दूषयीषीध्वं दूषयीषीय दूषयीषीवहि दूषयीषीमहि। लुङि परस्मैपदपक्षे अदूदुषत् अदूदुषताम् अदूदुषन् अदूदुषः अदूदुषतम् अदूदुषता अदूदुषम् अदूदुषाव अदूदुषाम। आत्मनेपदपक्षे अदूदुषता अदूदुषेताम् अदूदुषन्त अदूदुषथाः अदूदुषेथाम् अदूदुषध्वम् अदूदुषे अदूदुषावहि अदूदुषामहि। लृङि परस्मैपदपक्षे अदूषयिष्यत् अदूषयिष्यताम् अदूषयिष्यन् अदूषयिष्यः अदूषयिष्यतम् अदूषयिष्यत अदूषयिष्यम् अदूषयिष्याव अदूषयिष्याम। आत्मनेपदपक्षे अदूषयिष्यत अदूषयिष्येताम् अदूषयिष्यन्त अदूषयिष्यथाः अदूषयिष्येथाम् अदूषयिष्यध्वम् अदूषयिष्ये अदूषयिष्यावहि अदूषयिष्यामहि। समीचीनम्। ततः अग्रिमं भवति अत्र सूत्रम् वा चित्तविरागे इति। वा इति अव्ययं भवति चित्तविरागे चित्तस्य विरागः चित्तविरागः तस्मिन् चित्तविरागे षष्ठी भवति षष्ठी तत्पुरुषसमासो भवति। वा इति अव्ययम् अस्ति एव। व्याख्याता कथयति ऊदुपधायाः इति दोषोणौ इति चानुवर्तते। तत्र कथयति चित्तविरागे दुष उपधायाः ऊद् वा स्यात् अणु इति फलितं। नाम तदेव गतसूत्रेण यत् कृतं तत् प्रकृते विकल्पेन भवति चित्तविरागार्थे गम्यमाने। अग्रे कथयति विरागपदस्य विवरणम् अप्रीतता इति मूले उक्तं खलु। मूले अपि उक्तं खलु किं विरागः अप्रीतता इच्छा विरहः इत्यर्थः। इच्छायाः विरहः इति भवति। चित्तं दूषयति दोषयति वा कामः इति उदाह्रियते। एवं खलु नाम कामः चित्तस्य दूषणं करोति इति चित्ते विकारम् उत्पादयति इति भावः।
नाम अत्र चित्तविरागार्थः गम्यमानः वर्तते। अप्रीतता नाम तृप्तेरभाव इव। व्याख्याता तु कथयति इच्छाविरहः, नैव इच्छाविरहः इति कथयति वा? अस्तु, इच्छा अविरहः इत्यपि भवितुमर्हति, परन्तु इच्छाविरहः इति उच्यमानं वर्तते। कामः चेत् इच्छा तु गम्यते एव खलु। अतः चित्तदोषे सति नाम कामद्वारा चित्तं दूष्यते, तत्र दोषः अस्ति, तर्हि तत्र इच्छाविरहत्वं यदि जातं तर्हि तु दोषराहित्यम् उत्पन्नं खलु। अतः इच्छाविरहः इति कथनं युज्यते वा न वा इति चिन्तनीयम् अस्ति। एवं खलु। आम्, तर्हि प्रकृते तद् ऊत्वस्य नाम उपधायाः ऊत्वस्य पक्षे दूषयति, तदभावपक्षे दोषयति, नाम तत्र दोषयति इत्यपि रूपं भविष्यति। तर्हि तस्मिन् पक्षे रूपाणि कथं? लटिपरस्मैपदपक्षे दोषयति, दोषयतः, दोषयन्ति, दोषयसि, दोषयथः, दोषयथ, दोषयामि, दोषयावः, दोषयामः। आत्मनेपदपक्षे दोषयते, दोषयेते, दोषयन्ते, दोषयसे, दोषयेथे, दोषयध्वे, दोषये, दोषयावहे, दोषयामहे। लिटिपरस्मैपदपक्षे दोषयाञ्चकार, दोषयाञ्चक्रतुः, दोषयाञ्चक्रुः, दोषयाञ्चकर्थ, दोषयाञ्चक्रतुः, दोषयाञ्चक्र, दोषयाञ्चकर, दोषयाञ्चकार, दोषयाञ्चक्र, दोषयाञ्चकृव, दोषयाञ्चकृम। भुविलिटि दोषयां बभूव, दोषयां बभूवतुः, दोषयां बभूवुः, दोषयां बभूविथ, दोषयां बभूवथुः, दोषयां बभूव, दोषयां बभूव, दोषयां बभूविव, दोषयां बभूविम। असिलिटि दोषयामास, दोषयामासतुः, दोषयामासुः, दोषयामासिथ, दोषयामासथुः, दोषयामास, दोषयामास, दोषयामासिव, दोषयामासिम। आत्मनेपदे दोषयाञ्चक्रे, दोषयाञ्चक्राते, दोषयाञ्चक्रिरे, दोषयाञ्चक्रिषे, दोषयाञ्चक्राथे, दोषयाञ्चक्रिड्वे, दोषयाञ्चक्रे, दोषयाञ्चक्रिवहे, दोषयाञ्चक्रिमहे। ततः अग्रे लुटिपरस्मैपदपक्षे दोषयिता, दोषयितारौ, दोषयितारः, दोषयितासि, दोषयितास्थः, दोषयितास्थ, दोषयितास्मि, दोषयितास्वः, दोषयितास्मः। आत्मनेपदपक्षे दोषयिता, दोषयितारौ, दोषयितारः, दोषयितासे, दोषयितासाथे, दोषयिताद्वे, दोषयिताहे, दोषयितास्वहे, दोषयितास्महे। लृटिपरस्मैपदपक्षे दोषयिष्यति, दोषयिष्यतः, दोषयिष्यन्ति, दोषयिष्यसि, दोषयिष्यथः, दोषयिष्यथ, दोषयिष्यामि, दोषयिष्यावः, दोषयिष्यामः। आत्मनेपदपक्षे दोषयिष्यते, दोषयिष्येते, दोषयिष्यन्ते, दोषयिष्यसे, दोषयिष्येथे, दोषयिष्यध्वे, दोषयिष्ये, दोषयिष्यावहे, दोषयिष्यामहे। लोटिपरस्मैपदपक्षे दोषयतु, दोषयतात्, दोषयतां, दोषयन्तु, दोषय, दोषयतात्, दोषयतं, दोषयत, दोषयाणि, दोषयाव, दोषयाम। आत्मनेपदपक्षे दोषयतां, दोषयेतां, दोषयन्तां, दोषयस्व, दोषयेथां, दोषयध्वं, दोषयै, दोषयावहै, दोषयामहै। लङि परस्मैपदपक्षे अदोषयत्, अदोषयताम्, अदोषयन्, अदोषयः, अदोषयतम्, अदोषयत, अदोषयम्, अदोषयाव, अदोषयाम। आत्मनेपदपक्षे अदोषयत, अदोषयेताम्, अदोषयन्त, अदोषयथाः, अदोषयेथाम्, अदोषयध्वम्, अदोषये, अदोषयावहि, अदोषयामहि। ततः विधिलिङि परस्मैपदपक्षे दोषयेत्, दोषयेतां, दोषयेयुः, दोषयेः, दोषयेतं, दोषयेत, दोषयेयं, दोषयेव, दोषयेम। आत्मनेपदपक्षे दोषयेत, दोषयेयातां, दोषयेरन्, दोषयेथाः, दोषयेयाथां, दोषयेध्वं, दोषयेय, दोषयेवहि, दोषयेमहि। ततः आशीर्लिङि परस्मैपदपक्षे दोष्यात्, दोष्यास्तां, दोष्यासुः, दोष्याः, दोष्यास्तं, दोष्यास्त, दोष्यासं, दोष्यास्व, दोष्यास्म। आत्मनेपदपक्षे दोषयिषीष्ट, दोषयिषीयास्तां, दोषयिषीरन्, दोषयिषीष्ठाः, दोषयिषीयास्थां, दोषयिषीध्वं, दोषयिषीय, दोषयिषीवहि, दोषयिषीमहि। ततः लुङि परस्मैपदपक्षे अदूदुषत्, अदूदुषताम्, अदूदुषन्, अदूदुषः, अदूदुषतम्, अदूदुषत, अदूदुषम्, अदूदुषाव, अदूदुषाम। आत्मनेपदपक्षे अदूदुषत, अदूदुषेताम्, अदूदुषन्त, अदूदुषथाः, अदूदुषेथाम्, अदूदुषध्वम्, अदूदुषे, अदूदुषावहि, अदूदुषामहि।
ततः लृङि परस्मैपदपक्षे अदोषयिष्यत् अदोषयिष्यताम् अदोषयिष्यन् अदोषयिष्यः अदोषयिष्यतम् अदोषयिष्यत अदोषयिष्यम् अदोषयिष्याव अदोषयिष्याम आत्मनेपदपक्षे अदोषयिष्यत अदोषयिष्येताम् अदोषयिष्यन्त अदोषयिष्यथाः अदोषयिष्येथाम् अदोषयिष्यध्वम् अदोषयिष्ये अदोषयिष्यावहि अदोषयिष्यामहि इति इमानि अत्र रूपाणि भवन्ति। ततः अग्रे उच्यते व्याख्याता अत्र इतोपि कथयन्नस्ति चित्तम् इति तु न पठितमस्माभिः पठनीयं। चित्तमिति कथयति चित्तं दुष्यति स्नानसन्ध्यावन्दनादिनित्यकर्मसु विरक्तं भवति इति। अस्तु अस्तु एवं नाम कामद्वारा तदा स्नानं कर्तव्यं तदपि न भाति, सन्ध्यावन्दनं नित्यकर्मादिकं सर्वाणि अपि गतानि भवन्ति, तथा रीत्या दुष्यति तत्प्रयोजयति कामः नाम तादृशे विरागे कामः प्रयोजयति इति भावः। अस्तु अग्रे मितां ह्रस्व इति मूले उक्तं खलु मितां ह्रस्वः भ्वादौ चुरादौ च मितः उक्ताः भवन्तः स्मरेयुः। घटादयो मितः इत्यादिकं सर्वं पूर्वं पठितमस्ति खलु। घटयति इति अस्ति नाम अत्र तदेव कः भावः नाम कथयति णौ मिताम् उपधायाः ह्रस्वः इति प्राग्व्याख्यातमपि स्मारयति इति भावः। अतः घटयति नाम तद् घट इति घटचेष्टायाम् इति उपाधिगणे यः धातुः पठितः तस्मात् णिचि परतः इदानीं वृद्धिः न जायते, परन्तु घटादयो मितः इति मित्त्वं भवति, मितां ह्रस्वः इत्यनेन तस्य ह्रस्वत्वं भवति। अतः घटि इत्येव धातुः भवति, घाटि इति धातुः न भवति। सम्यक्। अतः तत्र लटिपरस्मैपदपक्षे घटयति घटयतः घटयन्ति घटयसि घटयत्थः घटयथ घटयामि घटयावः घटयामः आत्मनेपदपक्षे घटयते घटयेते घटयन्ते घटयसे घटयेथे घटयध्वे घटये घटयावहे घटयामहे। लिटिपरस्मैपदपक्षे घटयाञ्चकार घटयाञ्चक्रतुः घटयाञ्चक्रुः घटयाञ्चकर्थ घटयाञ्चक्रतुः घटयाञ्चक्र घटयाञ्चकार घटयाञ्चक्र घटयाञ्चकृप घटयाञ्चकृम भुविरिटि घटयां बभूव घटयां बभूवतुः घटयां बभूवुः घटयां बभूविध घटयां बभूवथुः घटयां बभूव घटयां बभूव घटयां बभूविव घटयां बभूविम असिरिटि घटयामास घटयामासतुः घटयामासुः घटयामासिथ घटयामासथुः घटयामास घटयामास घटयामासिव घटयामासिम। आत्मनेपदपक्षे घटयाञ्चक्रे घटयाञ्चक्राते घटयाञ्चक्रिरे घटयाञ्चकृषे घटयाञ्चक्राथे घटयाञ्चकृड्वे घटयाञ्चक्रे घटयाञ्चकृभे घटयाञ्चकृमहे। ततः लुटिपरस्मैपदपक्षे घटयिता घटयितारौ घटयितारः घटयितासि घटयितास्तः घटयितास्थ घटयितास्मि घटयितास्वः घटयितास्मः। आत्मनेपदपक्षे घटयिता घटयितारौ घटयितारः घटयितासे घटयितासाथे घटयिताद्भे घटयिताहे घटयितास्वहे घटयितास्महे। लृटिपरस्मैपदपक्षे घटयिष्यति घटयिष्यतः घटयिष्यन्ति घटयिष्यसि घटयिष्यथः घटयिष्यथः घटयिष्यामि घटयिष्यावः घटयिष्यामः। आत्मनेपदपक्षे घटयिष्यते घटयिष्येते घटयिष्यन्ते घटयिष्यसे घटयिष्येथे घटयिष्यध्वे घटयिष्ये घटयिष्यावहे घटयिष्यामहे। लोटिपरस्मैपदपक्षे घटयतु घटयतात् घटयतां घटयन्तु घटय घटयतात् घटयतं घटयत घटयानि घटयाव घटयाम। आत्मनेपदपक्षे घटयतां घटयेतां घटयन्तां घटयस्व घटयेथां घटयध्वं घटयै घटयावहै घटयामहै। ततः लङिपरस्मैपदपक्षे अघटयत् अघटयताम् अघटयन् अघटयः अघटयतम् अघटयत अघटयम् अघटयाव अघटयाम। आत्मनेपदपक्षे अघटयत अघटयेताम् अघटयन्त अघटयथाः अघटयेथाम् अघटयध्वम् अघटये अघटयावहि अघटयामहि। ततः लिङिपरस्मैपदपक्षे घटयेत् घटयेतां घटयेयुः घटयेः घटयेतं घटयेत घटयेयं घटयेव घटयेम। आत्मनेपदपक्षे घटयेत घटयेयातां घटयेरन् घटयेथाः घटयेयाथां घटयेध्वं घटयेय घटयेवहि घटयेमहि।
ततः आशीलिङ्गि परस्मैपदपक्षे घट्यात् घट्यास्तां घट्यासुः घट्याः घट्यास्तं घट्यास्त घट्यासं घट्यास्व घट्यास्म आत्मनेपदपक्षे घटयीशीष्ट घटयीषीयास्तां घटयीषीरन् घटयीशीष्ठाः घटयीषीयास्थां घटयीषीढ्वं घटयीषीय घटयीषीवहि घटयीषीमहि। ततः लुङि परस्मैपदपक्षे अजीघटत् अजीघटताम् अजीघटन् अजीघटः अजीघटतम् अजीघटत अजीघटम् अजीघटाव अजीघटाम आत्मनेपदपक्षे अजीघटता अजीघटेताम् अजीघटन्त अजीघटथाः अजीघटेथाम् अजीघटध्वम् अजीघटे अजीघटावहि अजीघटामहि। तथा लृङि परस्मैपदपक्षे अघटयिष्यत् अघटयिष्यताम् अघटयिष्यन् अघटयिष्यः अघटयिष्यतम् अघटयिष्यत अघटयिष्यम् अघटयिष्याव अघटयिष्याम आत्मनेपदपक्षे अघटयिष्यता अघटयिष्येताम् अघटयिष्यन्त अघटयिष्यथाः अघटयिष्येथाम् अघटयिष्यध्वम् अघटयिष्ये अघटयिष्यावहि अघटयिष्यामहि इति इमानि अत्र रूपाणि भवन्ति। इदानीम् अग्रे तत्र गणसूत्रम् एकं पूर्वं पठितमासीत् अस्माभिः, भ्वादिगणे एव पठितं। तत्र तत्स्मारयति जनीजृष जन इति जरयति जृणास्तेस्तु जारयति। अस्तु, कथयति इदमपि व्याख्यातं स्मार्यते इति। कथं तत् सूत्रं? जनीजृष क्नसु रञ्जोमन्ताश्च इति। जनी जृष क्नसु रञ्ज और रञ्ज किञ्च अमन्ताः सन्ति ये धातवः खलु, तेषाम् एतेषां धातूनामपि मिद्वद्भावः भवति। मितां ह्रस्वः इति ततः प्रवर्तते। सम्यक्। अतः मूले जनयति इति दत्तं। तत्र जनी प्रादुर्भावे इति दिवादिगणे यः पठितः धातुः तस्मात् णिचि परतः वृद्धिः भवति। जान इ वृद्धेः अनन्तरं ह्रस्वः जायते, जनि इति तत्र सम्पद्यते धातुः। अस्य लटि परस्मैपदपक्षे आम् न परन्तु अत्र कश्चन विशेषः द्रष्टव्यः वर्तते। प्रकृते णिचश्च इत्यनेन उभयपदित्वं प्राप्तं, परन्तु बुधयुधनशजनयं पुरुद्रुसुरुभ्योणेः बुधयुधनशजने तत्र जन इत्यपि अस्ति। अतः परस्मैपदत्वमेव भवति। कर्तृगामिक्रियाफले अपि परस्मैपदत्वमेव भवति इति अत्र अवधेयम्। अस्तु, तर्हि परस्मैपदे एव रूपाणि भविष्यन्ति। जनयति जनयतः जनयन्ति जनयसि जनयथः जनयथ जनयामि जनयावः जनयामः। लिटि जनयाञ्चकार जनयाञ्चक्रतुः जनयाञ्चक्रुः जनयाञ्चकर्थ जनयाञ्चक्रतुः जनयाञ्चक्र जनयाञ्चकार जनयाञ्चकर जनयाञ्चक्रुः जनयाञ्चक्रिम। भुविलिटि जनयां बभूव जनयां बभूवतुः जनयां बभूवुः जनयां बभूविथ जनयां बभूवथुः जनयां बभूव जनयां बभूव जनयां बभूविव जनयां बभूविम। असिलिटि जनयामास जनयामासतुः जनयामासुः जनयामासिथ जनयामासथुः जनयामास जनयामास जनयामासिव जनयामासिम। ततः लुटि तत्र जनयिता जनयितारौ जनयितारः जनयितासि जनयितास्थः जनयितास्थ जनयितास्मि जनयितास्वः जनयितास्मः। लृटि जनयिष्यति जनयिष्यतः जनयिष्यन्ति जनयिष्यसि जनयिष्यथः जनयिष्यथः जनयिष्यामि जनयिष्यावः जनयिष्यामः। लोटि जनयतु जनयतात् जनयतां जनयन्तु जनय जनयतात् जनयतं जनयत जनयानि जनयाव जनयाम। लङि अजनयत् अजनयताम् अजनयन् अजनयः अजनयतम् अजनयत अजनयम् अजनयाव अजनयाम। विधिलिङि जनयेत् जनयेतां जनयेयुः जनयेः जनयेतं जनयेत जनयेयं जनयेव जनयेम। आशीलिङि जन्यात् जन्यास्तां जन्यासुः जन्याः जन्यास्तं जन्यास्त जन्यासं जन्यासु जन्यास्म। लुङि अजीजनत् अजीजनताम् अजीजनन् अजीजनः अजीजनतम् अजीजनत अजीजनम् अजीजनाव अजीजनाम। लृङि अजनिष्यत् अजनिष्यताम् अजनिष्यन् अजनिष्यः अजनिष्यतम् अजनिष्यत अजनिष्यम् अजनिष्याव अजनिष्याम इति इमानि रूपाणि भवन्ति।
जरयति इत्यपि अस्ति खलु, तदेव जृषवयोहानो इत्यपि दिवादिगणे एव सूत्रं धातुः पठितः। अत्र तदेव जृधातोः प्रेरणार्थके णिचि नाम हेतुमण्णिचि सति वृद्धिः जायते। जार इ इत्यवस्थायां जनि जृष नसुरञ्जोमन्ताश्च इत्यनेन सूत्रेण तत्र उपधा ह्रस्वः भवति। नैव एतेन मिद्भावः भवति, मितां ह्रस्वः इत्यनेन ह्रस्वः जायते। जरि इति धातुः तत्र सम्पद्यते। अत्र लटि परस्मैपदपक्षे जरयति जरयतः जरयन्ति जरयसि जरयथः जरयथ जरयामि जरयावः जरयामः। आत्मनेपदपक्षे जरयते जरयेते जरयन्ते जरयसे जरयेथे जरयध्वे जरये जरयावहे जरयामहे। लिटि परस्मैपदपक्षे जरयाञ्चकार जरयाञ्चक्रतुः जरयाञ्चक्रुः जरयाञ्चकर्थ जरयाञ्चक्रतुः जरयाञ्चक्र जरयाञ्चकार जरयाञ्चकर जरयाञ्चकृव जरयाञ्चकृम। ततः भुविलिटि जरयां बभूव जरयां बभूवतुः जरयां बभूवुः जरयां बभूविथ जरयां बभूवथुः जरयां बभूव जरयां बभूव जरयां बभूविव जरयां बभूविम। असिलिटि जरयामास जरयामासतुः जरयामासुः जरयामासिथ जरयामासथुः जरयामास जरयामास जरयामासिव जरयामासिम। आत्मनेपदपक्षे जरयाञ्चक्रे जरयाञ्चक्राते जरयाञ्चक्रिरे जरयाञ्चक्रिषे जरयाञ्चक्राथे जरयाञ्चक्रिड्वे जरयाञ्चक्रे जरयाञ्चक्रिवहे जरयाञ्चक्रिमहे। ततः लुटि परस्मैपदपक्षे जरयिता जरयितारौ जरयितारः जरयितासि जरयितास्थः जरयितास्थ जरयितास्मि जरयितास्वः जरयितास्मः। आत्मनेपदपक्षे जरयिता जरयितारौ जरयितारः जरयितासे जरयितासाथे जरयिताध्वे जरयिताहे जरयितास्वहे जरयितास्महे। लृटि परस्मैपदपक्षे जरयिष्यति जरयिष्यतः जरयिष्यन्ति जरयिष्यसि जरयिष्यथः जरयिष्यथः जरयिष्यामि जरयिष्यावः जरयिष्यामः। आत्मनेपदपक्षे जरयिष्यते जरयिष्येते जरयिष्यन्ते जरयिष्यसे जरयिष्येथे जरयिष्यध्वे जरयिष्ये जरयिष्यावहे जरयिष्यामहे। लोटि परस्मैपदपक्षे जरयतु जरयतात् जरयतां जरयन्तु जरय जरयतात् जरयतं जरयत जरयाणि जरयाव जरयाम। आत्मनेपदपक्षे जरयतां जरयेतां जरयन्तां जरयस्व जरयेथां जरयध्वं जरयै जरयावहै जरयामहे। लङि परस्मैपदपक्षे अजरयत् अजरयताम् अजरयन् अजरयः अजरयतम् अजरयत अजरयम् अजरयाव अजरयाम। आत्मनेपदपक्षे अजरयता अजरयेताम् अजरयन्त अजरयथाः अजरयेथाम् अजरयध्वम् अजरये अजरयावहि अजरयामहि। विधिलिङि परस्मैपदपक्षे जरयेत् जरयेतां जरयेयुः जरयेः जरयेतं जरयेत जरयेयं जरयेव जरयेम। आत्मनेपदपक्षे जरयेत जरयेयातां जरयेरं जरयेथाः जरयेयाथां जरयेध्वं जरयेय जरयेवहि जरयेमहि। आश्लिङि परस्मैपदपक्षे जर्याज्जर्यास्तां जर्यासुः जर्याः जर्यास्तं जर्यास्त जर्यासं जर्यासु जर्यास्म। आत्मनेपदपक्षे जरयिषीष्ठ जरयिषीयास्तां जरयिषीरं जरयिषीष्ठाः जरयिषीयास्थां जरयिषीढ्वं जरयिषीय जरयिषीवहि जरयिषीमहि। ततः लुङि परस्मैपदपक्षे अजीजरत् अजीजरताम् अजीजरन् अजीजरः अजीजरतम् अजीजरत अजीजरम् अजीजराव अजीजराम। आत्मनेपदपक्षे अजीजरत अजीजरेताम् अजीजरन्त अजीजरथाः अजीजरेथाम् अजीजरध्वम् अजीजरे अजीजरावहि अजीजरामहि। लृङि परस्मैपदपक्षे अजरयिष्यत् अजरयिष्यताम् अजरयिष्यन् अजरयिष्यः अजरयिष्यतम् अजरयिष्यत अजरयिष्यम् अजरयिष्याव अजरयिष्याम। आत्मनेपदपक्षे अजरयिष्यत अजरयिष्येताम् अजरयिष्यन्त अजरयिष्यथाः अजरयिष्येथाम् अजरयिष्यध्वम् अजरयिष्ये अजरयिष्यावहि अजरयिष्यामहि इति इमानि अत्र रूपाणि भवन्ति। अग्रे कथयति जृणातेस्त्विति मूले उक्तं खलु जृणातेस्तु जारयति। व्याख्याता कथयति श्नाविकरणस्य जनीजृष इति नैव श्नाविकरणस्य अशित्वात् नमित्वम् इति भावः इति। एवं खलु तत्र जनीजृष एवमेवं जृष इति पठितः खलु, सूत्रे एव पठितः खलु, जृष षित् पठितः। अतः अशित् यः वर्तते
तस्य तु मित्वं न भवति इति भावः। अतः तत्र तु जारयति इत्येव भवति। तर्हि तत्र लटि परस्मैपदपक्षे जारयति, जारयतः, जारयन्ति, जारयसि, जारयथः, जारयथ, जारयामि, जारयावः, जारयामः। आत्मनेपदपक्षे जारयते, जारयेते, जारयन्ते, जारयसे, जारयेथे, जारयध्वे, जारये, जारयावहे, जारयामहे। ततः लिटि परस्मैपदपक्षे जारयान् चकार, जारयान् चक्रतुः, जारयान् चक्रुः, जारयान् चकर्थ, जारयान् चक्रथुः, जारयान् चक्र, जारयान् चकार, जारयान् चकर, जारयान् चक्रुः, जारयान् चक्रिम। भुविलिटि जारयां बभूव, जारयां बभूवतुः, जारयां बभूवुः, जारयां बभूविथ, जारयां बभूवथुः, जारयां बभूव, जारयां बभूव, जारयां बभूविव, जारयां बभूविम। असिलिटि जारयामास, जारयामासतुः, जारयामासुः, जारयामासिथ, जारयामासथुः, जारयामास, जारयामास, जारयामासिव, जारयामासिम। आत्मनेपदपक्षे जारयान् चक्रे, जारयान् चक्राते, जारयान् चक्रिरे, जारयान् चक्रिषे, जारयान् चक्राथे, जारयान् चक्रिड्वे, जारयान् चक्रे, जारयान् चक्रिवहे, जारयान् चक्रिमहे। ततः लुटि परस्मैपदपक्षे जारयिता, जारयितारौ, जारयितारः, जारयितासि, जारयितास्थः, जारयितास्थ, जारयितास्मि, जारयितास्वः, जारयितास्मः। आत्मनेपदपक्षे जारयिता, जारयितारौ, जारयितारः, जारयितासे, जारयितासाथे, जारयिताध्वे, जारयिताहे, जारयितास्वहे, जारयितास्महे। लृटि परस्मैपदपक्षे जारयिष्यति, जारयिष्यतः, जारयिष्यन्ति, जारयिष्यसि, जारयिष्यथः, जारयिष्यथ, जारयिष्यामि, जारयिष्यावः, जारयिष्यामः। आत्मनेपदपक्षे जारयिष्यते, जारयिष्येते, जारयिष्यन्ते, जारयिष्यसे, जारयिष्येथे, जारयिष्यध्वे, जारयिष्ये, जारयिष्यावहे, जारयिष्यामहे। लोटि परस्मैपदपक्षे जारयतु, जारयतात्, जारयतां, जारयन्तु, जारय, जारयतात्, जारयतं, जारयत, जारयाणि, जारयाव, जारयाम। आत्मनेपदपक्षे जारयतां, जारयेतां, जारयन्तां, जारयस्व, जारयेथां, जारयध्वं, जारयै, जारयावहै, जारयामहै। ततः लङि परस्मैपदपक्षे अजारयत्, अजारयताम्, अजारयन्, अजारयः, अजारयतम्, अजारयत, अजारयम्, अजारयाव, अजारयाम। आत्मनेपदपक्षे अजारयता, अजारयेताम्, अजारयन्त, अजारयथाः, अजारयेथाम्, अजारयध्वम्, अजारये, अजारयावहि, अजारयामहि। विधिलिङि परस्मैपदपक्षे जारयेत्, जारयेतां, जारयेयुः, जारयेः, जारयेतं, जारयेत, जारयेयं, जारयेव, जारयेम। आत्मनेपदपक्षे जारयेत, जारयेयातां, जारयेरन्, जारयेथाः, जारयेयाथां, जारयेध्वं, जारयेय, जारयेवहि, जारयेमहि। आशीलिङि परस्मैपदपक्षे जार्यात्, जार्यास्तां, जार्यासुः, जार्याः, जार्यास्तं, जार्यास्त, जार्यासं, जार्यास्व, जार्यास्म। आत्मनेपदपक्षे जारयीषीष्ट, जारयीषीयास्तां, जारयीषीरन्, जारयीषीष्ठाः, जारयीषीयास्थां, जारयीषीध्वं, जारयीषीय, जारयीषीवहि, जारयीषीमहि। लुङि परस्मैपदपक्षे अजीजरत्, अजीजरताम्, अजीजरन्, अजीजरः, अजीजरतम्, अजीजरत, अजीजरम्, अजीजराव, अजीजराम। आत्मनेपदपक्षे अजीजरत, अजीजरेताम्, अजीजरन्त, अजीजरथाः, अजीजरेथाम्, अजीजरध्वम्, अजीजरे, अजीजरावहि, अजीजरामहि। लृङि परस्मैपदपक्षे अजारयिष्यत्, अजारयिष्यताम्, अजारयिष्यन्, अजारयिष्यः, अजारयिष्यतम्, अजारयिष्यत, अजारयिष्यम्, अजारयिष्याव, अजारयिष्याम। आत्मनेपदपक्षे अजारयिष्यत, अजारयिष्येताम्, अजारयिष्यन्त, अजारयिष्यथाः, अजारयिष्येथाम्, अजारयिष्यध्वम्, अजारयिष्ये, अजारयिष्यावहि, अजारयिष्यामहि। इति इमानि अत्र रूपाणि भवन्ति। अग्रे प्रकृते वार्तिकमुच्यते रञ्जेर्णौ मृगरमणे नलोप इति वक्तव्यः इति। तत्र आम् रञ्जधातोः विषये इदानीम् उच्यमानमस्ति। रञ्जरागे किमुच्यते? व्याख्याता कथयति अणेः कित्वाभावात् अनिदिताम् इत्यप्राप्तौ वचनम् इति अस्ति। तत्र तदेव नाम अणेः कित्वात् नाम अणिः यः भवति सः कित्वं न भजते एवं खलु। रञ्जरागार्थकः अयं धातुः अस्माभिः भ्वादौ अपि पठितः, दिवादौ अपि पठितः।
एवं खलु नाम कित् परकत्वे सत्येव खलु अनिदित अस्ति धातुः चेत् तस्य नकारस्य लोपः क्रियते अनिदिताम् इत्यादिना सूत्रेण णिचः तु कित्वं न भवति अतः न लोपः न प्राप्तः इति कृत्वा इदं वचनमत्र आरभ्यते एवं खलु रञ्जेहिणौ नाम रञ्जधातोः णौ अर्थात् णिचि परतः मृगरमणार्थे न लोपः वक्तव्यः कथयति मृगरमणपदस्य विवरणम् आखेटकम् इति मूले मूले पश्यन्तु मृगरमणम् आखेटकं मृगयेत्यर्थः मृगाणां ग्रहणम् इति भावः अथवा मारणम् अपि केचन कुर्वन्ति मांसाहारिणः रजयति मृगान् इति मूले रूपं दत्तं खलु अग्रे कथयति रञ्जरागे शब्दिकरणः रञ्जेश्च इति शपि न लोपः रञ्जति मृगाः ग्राह्याः भवन्ति तान् मृगान् तादृकव्यापारविषयान् करोति मृगवधासक्तो राजादिः इत्यर्थः अत्र नकारलोपः इति सम्यक् प्रत्युदाहरणमपि अस्ति तदग्रे द्रक्ष्यामः आदौ नलोपपक्षे अत्र रूपाणि कथयामः तत्र लटिपरस्मैपदपक्षे रजयति रजयतः रजयन्ति रजयसि रजयत्थः रजयथ रजयामि रजयावः रजयामः आत्मनेपदपक्षे रजयते रजयेते रजयन्ते रजयसे रजयेथे रजयद्भे रजये रजयावहे रजयामहे सम्यक् ततः आम् लिटि परस्मैपदपक्षे रजयाञ्चकार रजयाञ्चक्रतुः रजयाञ्चक्रुः रजयाञ्चक्रथ रजयाञ्चक्रतुः रजयाञ्चक्र रजयाञ्चकार रजयाञ्चकर रजयाञ्चकृव रजयाञ्चकृम भूरिडि रजयां बभूव रजयां बभूवतुः रजयां बभूवुः रजयां बभूविध रजयां बभूवथुः रजयां बभूव रजयां बभूव रजयां बभूविव रजयां बभूविम असिलिटि रजयामास रजयामासतुः रजयामासुः रजयामासिथ रजयामासतुः रजयामास रजयामास रजयामासिव रजयामासिम एवं खलु ततः आत्मनेपदपक्षे रजयाञ्चक्रे रजयाञ्चक्राते रजयाञ्चक्रिरे रजयाञ्चकृषे रजयाञ्चक्राथे रजयाञ्चकृड्भे रजयाञ्चक्रे रजयाञ्चकृवहे रजयाञ्चक्रिमहे लुटि परस्मैपदपक्षे रजयिता रजयितारौ रजयितारः रजयितासि रजयितास्थः रजयितास्थ रजयितास्मि रजयितास्वः रजयितास्मः आत्मनेपदपक्षे रजयिता रजयितारौ रजयितारः रजयितासे रजयितासाथे रजयिताद्भे रजयिताहे रजयितास्वहे रजयितास्महे लुटि परस्मैपदपक्षे रजयिष्यति रजयिष्यतः रजयिष्यन्ति रजयिष्यसि रजयिष्यथः रजयिष्यथः रजयिष्यामि रजयिष्यावः रजयिष्यामः आत्मनेपदपक्षे रजयिष्यते रजयिष्येते रजयिष्यन्ते रजयिष्यसे रजयिष्येथे रजयिष्यद्भे रजयिष्ये रजयिष्यावहे रजयिष्यामहे लोटि परस्मैपदपक्षे रजयतु रजयतात् रजयतां रजयन्तु रजय रजयतात् रजयतं रजयत रजयाणि रजयाव रजयाम आत्मनेपदपक्षे रजयतां रजयेतां रजयन्तां रजयस्व रजयेथां रजयध्वं रजयै रजयावहै रजयामहि लङि परस्मैपदपक्षे अरजयत् अरजयताम् अरजयन् अरजयः अरजयतम् अरजयत अरजयम् अरजयाव अरजयाम आत्मनेपदपक्षे अरजयत अरजयेताम् अरजयन्त अरजयथाः अरजयेथाम् अरजयध्वम् अरजये अरजयावहि अरजयामहि विधिलिङ्गि परस्मैपदपक्षे रजयेत् रजयेतां रजयेयुः रजयेः रजयेतं रजयेत रजयेयं रजयेव रजयेम आत्मनेपदपक्षे रजयेत रजयेयातां रजयेरन् रजयेथाः रजयेयाथां रजयेध्वं रजयेय रजये रजयेय रजये वहि रजयेमहि आशीलिङ्गि परस्मैपदपक्षे रज्जात् रज्जास्तां रज्जासुः रज्जाः रज्जास्तं रज्जास्त रज्जासं रज्जास्व रज्जास्म आत्मनेपदपक्षे रजयीषीष्ट रजयीषीयास्तां रजयीषीरन् रजयीषीष्ठाः रजयीषीयास्थां रजयीषीढ्वं रजयीषीय रजयीषीवहि रजयीषीमहि ततः लुङि परस्मैपदपक्षे अरीरजत् अरीरजताम् अरीरजन् अरीरजः अरीरजतम् अरीरजत अरीरजम् अरीरजाव अरीरजाम आत्मनेपदपक्षे अरीरजत अरीरजेताम् अरीरजन्त अरीरजथाः अरीरजेथाम् अरीरजध्वम् अरीरजे अरीरजावहि अरीरजामहि विधिलिङ्गि परस्मैपदपक्षे अरजयिष्यत् अरजयिष्यताम्
अरजयिष्यत् अरजयिष्यताम् अरजयिष्यन् अरजयिष्यः अरजयिष्यतम् अरजयिष्यत अरजयिष्यम् अरजयिष्याव अरजयिष्याम आत्मनेपदपक्षे अरजयिष्यत अरजयिष्येताम् अरजयिष्यन्त अरजयिष्यथाः अरजयिष्येथाम् अरजयिष्यध्वम् अरजयिष्ये अरजयिष्यावहि अरजयिष्यामहि इति इमानि च तत्र रूपाणि भवन्ति। अग्रे कथयति मृग इति किं नाम तदेव मृगरमणे एव अयं न लोपः इति तत्र कथयति रञ्जयति पक्षिणः कथयति व्याख्याता रञ्जयति पक्षिणः इति पक्षिणो रञ्जति नाम ग्राह्याः भवन्ति तान् व्यापारविषयान् करोति इत्यर्थः पक्षिग्रहणमिदं न मृगया इति मन्यते एवं खलु। अग्रे मूले कथयति व्याख्याता इङ्गितं करोति रञ्जयति मृगान् तृणदानेन इति रमणाद् अन्यत्र तु रञ्जयति मृगान् तृणदानेन तत्रापि रञ्जयति इत्येव भविष्यति एवं खलु। कथयति धावतः मृगान् रक्षणाय तृणसमर्पणेन बन्धनस्थान् अगान् करोति इत्यर्थः बन्धनस्थान् अगान् करोति इत्यर्थः। तत्र नाम रमणार्थः अत्र नास्ति रञ्जयति पक्षिणः इत्यत्रापि अपि रमणात् भिन्ने अर्थे अपि तत्र न लोपः न भवति रञ्जयति मृगान् तृणदानेन इत्यत्रापि रमणार्थः नास्ति अतः न लोपः न भवति तावदेव एवं खलु। अस्तु तर्हि अत्र कथं रूपाणि रञ्जयति रञ्जयतः रञ्जयन्ति रञ्जयसि रञ्जयथः रञ्जयथ रञ्जयामि रञ्जयावः रञ्जयामः आत्मनेपदपक्षे रञ्जयते रञ्जयेते रञ्जयन्ते रञ्जयसे रञ्जयेथे रञ्जयध्वे रञ्जये रञ्जयावहे रञ्जयामहे लिटि परस्मैपदपक्षे रञ्जयाञ्चकार रञ्जयाञ्चक्रतुः रञ्जयाञ्चक्रुः रञ्जयाञ्चकर्थ रञ्जयाञ्चक्रतुः रञ्जयाञ्चक्र रञ्जयाञ्चकार रञ्जयाञ्चकर रञ्जयाञ्चकृ रञ्जयाञ्चकृम भुवि लिटि रञ्जयां बभूव रञ्जयां बभूवतुः रञ्जयां बभूवुः रञ्जयां बभूविध रञ्जयां बभूवथुः रञ्जयां बभूव रञ्जयां बभूव रञ्जयां बभूविव रञ्जयां बभूविम असि लिटि रञ्जयामास रञ्जयामासतुः रञ्जयामासुः रञ्जयामासिथ रञ्जयामासथुः रञ्जयामास रञ्जयामास रञ्जयामासिव रञ्जयामासिम आत्मनेपदपक्षे रञ्जयाञ्चक्रे रञ्जयाञ्चक्राते रञ्जयाञ्चक्रिरे रञ्जयाञ्चक्रिषे रञ्जयाञ्चक्राथे रञ्जयाञ्चक्रिड्वे रञ्जयाञ्चक्रे रञ्जयाञ्चक्रिवहे रञ्जयाञ्चक्रिमहे लुटि परस्मैपदपक्षे रञ्जयिता रञ्जयितारौ रञ्जयितारः रञ्जयितासे रञ्जयितासाथे नैव रञ्जयितासि रञ्जयितास्थः रञ्जयितास्थ रञ्जयितास्मि रञ्जयितास्वः रञ्जयितास्मः आत्मनेपदपक्षे रञ्जयिता रञ्जयितारौ रञ्जयितारः रञ्जयितासे रञ्जयितासाथे रञ्जयिताद्भे रञ्जयिताहे रञ्जयितास्वहे रञ्जयितास्महे लृटि परस्मैपदपक्षे रञ्जयिष्यति रञ्जयिष्यतः रञ्जयिष्यन्ति रञ्जयिष्यसि रञ्जयिष्यत्थः रञ्जयिष्यथ रञ्जयिष्यामि रञ्जयिष्यावः रञ्जयिष्यामः आत्मनेपदपक्षे रञ्जयिष्यते रञ्जयिष्येते रञ्जयिष्यन्ते रञ्जयिष्यसे रञ्जयिष्येथे रञ्जयिष्यद्वे रञ्जयिष्ये रञ्जयिष्यावहे रञ्जयिष्यामः ततः लोटि परस्मैपदपक्षे रञ्जयतु रञ्जयतात् रञ्जयतां रञ्जयन्तु रञ्जय रञ्जयतात् रञ्जयतं रञ्जयत रञ्जयाणि नैव रञ्जयानि रञ्जयाव रञ्जयाम आत्मनेपदपक्षे रञ्जयतां रञ्जयेतां रञ्जयन्तां रञ्जयस्व रञ्जयेथां रञ्जयध्वं रञ्जयै रञ्जयावहै रञ्जयामहि ततः लङि परस्मैपदपक्षे अरञ्जयत् अरञ्जयताम् अरञ्जयन् अरञ्जयः अरञ्जयतम् अरञ्जयत अरञ्जयम् अरञ्जयाव अरञ्जयाम आत्मनेपदपक्षे अरञ्जयत अरञ्जयेताम् अरञ्जयन्त अरञ्जयथाः अरञ्जयेथाम् अरञ्जयध्वम् अरञ्जये अरञ्जयावहि अरञ्जयामहि ततः विधिलिङि परस्मैपदपक्षे रञ्जयेत् रञ्जयेतां रञ्जयेयुः रञ्जयेः रञ्जयेतं रञ्जयेत रञ्जयेयं रञ्जयेव रञ्जयेम आत्मनेपदपक्षे
रञ्जयेत रञ्जयेयातां रञ्जयेरन् रञ्जयेथाः रञ्जयेयाथां रञ्जयेध्वं रञ्जयेय रञ्जयेवहि रञ्जयेमहि। समीचीनं। लिटि परस्मैपदपक्षे न लोपः भविष्यति। रज्जात् रज्जास्तां रज्जासुः रज्जाः रज्जास्तं रज्जास्त रज्जासं रज्जास्व रज्जास्मात्मनेपदपक्षे रञ्जयीषीष्टरञ्जयीषीयास्तां रञ्जयीषीरन् रञ्जयीषीष्ठाः रञ्जयीषीयास्थां रञ्जयीषीढ्वं रञ्जयीषीय रञ्जयीषीवहि रञ्जयीषीमहि। लुङि परस्मैपदपक्षे अररञ्जत् अररञ्जताम् अररञ्जन् अररञ्जः अररञ्जतम् अररञ्जत अररञ्जम् अररञ्जाव अररञ्जाम। आत्मनेपदपक्षे अररञ्जत अररञ्जेताम् अररञ्जन्त अररञ्जथाः अररञ्जेथाम् अररञ्जध्वम् अररञ्जे अररञ्जावहि अररञ्जामहि। ततः लृङि परस्मैपदपक्षे अरञ्जयिष्यत् अरञ्जयिष्यताम् अरञ्जयिष्यन् अरञ्जयिष्यः अरञ्जयिष्यतम् अरञ्जयिष्यत अरञ्जयिष्यम् अरञ्जयिष्याव अरञ्जयिष्याम। आत्मनेपदपक्षे अरञ्जयिष्यत अरञ्जयिष्येताम् अरञ्जयिष्यन्त अरञ्जयिष्यथाः अरञ्जयिष्येथाम् अरञ्जयिष्यध्वम् अरञ्जयिष्ये अरञ्जयिष्यावहि अरञ्जयिष्यामहि इति इमानि अत्र रूपाणि भवन्ति। समीचीनम्। अग्रे कथयति चुरादिषु इति। मूले पश्यन्तु। चुरादिषु ज्ञपादिश्चिङ् व्याख्याता कथयति चुरादिषु जपादिपञ्चकान्तरगतश्चिञधातुरस्ति। सम्यक् कथयति तस्मात् स्वार्थणिचि कृते चुर् इ चिस्फुरोर्णौ इति आत्वपक्षे पुकी किं जातं नाम का स्थितिः लब्धा। चा पु इ मित्वात् उपधाहरस्वे चपि चपयति इति रूपम्। एवं खलु। अतः चपयति इत्युक्तम्। आत्वाभावपक्षे वृद्धौ आयादेशे मित्तौ ह्रस्वे चययति इति रूपम् उक्तं चुरादौ इत्यर्थः। सम्यक्। परन्तु तदेव अत्र स्वार्थण्यन्तात् इदमस्ति। अत्र हेतुमण्णिचि यदि क्रियते तर्हि हेतुमण्णिचि सति णेरणेटि इति स्वार्थणिचः लोपः भवति। वा न वा। अतः चपि इत्येव अवशिष्यते। वा न वा। चपि चै नाम अत्र ह्रस्वः भवति तस्मिन् पक्षे। अतः किमुक्तं नाम इति चुरादौ रूपम् उक्तम् अस्ति। अतः तत्र इमानि रूपाणि चपयति चययति इत्यादीनि रूपाणि अस्माभिः तत्र साधितानि सन्ति, उक्तानि चापि सन्ति। सम्यक्। अग्रे कः विशेषः अत्र उच्यमानः अस्ति चेत् चिनोतेस्तु चापयति चाययति। एवं खलु कथयति श्नुविकरणस्य नाम स्वादिगणस्थः यः चिय इति धातुः अस्ति। श्नुविकरणस्य तु चियधातोः हेतुमण्णौ चिस्फुरोर्णौ इति आत्वे पुकी मित्वाभावात् ह्रस्वाभावे चापयति इति रूपम्। आत्वाभावे विरुद्धौ आयादेशे मित्वात् ह्रस्वाभावे चाययति इति रूपम् इत्यर्थः। एवं खलु। अतः अत्र विशेषः अस्ति। अस्य रूपाणि वयं वदामः। आदौ तदेव पुकः पक्षे वदामः, तदनन्तरं तदभावः नाम आत्वपक्षे वदामः। आत्वाश्रितः पुक् तत्र भवति, तदनन्तरम् आत्वाभावपक्षे तु वृद्धिः आयादेशः एव भवति। चापि चायि इति धातुद्वयम् अत्र ण्यन्तत्वेन लभ्यते। अतः अत्र लटिपरस्मैपदपक्षे चापयति चापयतः चापयन्ति चापयसि चापयथः चापयथ चापयामि चापयावः चापयामः। आत्मनेपदपक्षे चापयते चापयेते चापयन्ते चापयसे चापयेथे चापयध्वे चापये चापयावहे चापयामहे। सम्यक्। लिटिपरस्मैपदपक्षे चापयाञ्चकार चापयाञ्चकृतुः चापयाञ्चकृः चापयाञ्चकर्थ चापयाञ्चकृतुः चापयाञ्चकार चापयाञ्चकार चापयाञ्चकर चापयाञ्चकृः चापयाञ्चकृ भूलिटि
चापयां बभूव चापयां बभूव तुः चापयां बभूवुः चापयां बभूविथ चापयां बभूव थुः चापयां बभूव चापयां बभूव चापयां बभूविव चापयां बभूविम असिडिटी चापयामास चापयामास तुः चापयामासुः चापयामासिथ चापयामास तुः चापयामास चापयामास चापयामासिव चापयामासिम आत्मनेपदपक्षे चापयां चक्रे चापयां चक्राते चापयां चक्रिरे चापयां चक्रिषे चापयां चक्राथे चापयां चक्रिड्वे चापयां चक्रे चापयां चक्रिवहे चापयां चक्रिमहे। एवं खलु लुट आरभ्य रूपाणि अग्रिमे पाठे वयं वदिष्यामः। अद्यतनपाठः तावत् अत्रैव उपसंह्रियते। मङ्गलं कुर्मः। श्रौत्रार्हन्ति चणैर्गुण्यैर्महर्षिभिर्हर्दिवं तोष्टुयमानोऽप्यगुणो विभुर्विजयतेतरां पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। एवञ्च णिच् प्रकरणस्यास्य अस्माकं क्रमे एष 15 पाठः सम्पन्नताङ्गतः। नमः सर्वेभ्यः श्रोतृभ्यः भवद्भ्यः।